ಹರಿಹರ ಓಂ ಶ್ರೀಮನ್ ನಾರಾಯಣೇಮ 70 1ನೇ ದಶಕಮ ಕೆಸಿ ವ್ಯೋಮಾಸುರಲ ವಧ ಯತ್ನೇಷು ಸರ್ವೇಶ್ವಪಿ ನಾವಕೇಸಿ ಯತ್ನೇಷು ಸರ್ವೇಶ್ವಪಿ ನಾವಕೇಸಿ केशीस भोजेषितु इष्टबन्धुः केशीस भोजेषितु इष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः सम्प्राप्तवान् सिन्धुजवाजिरूपः यत्नेषु सर्वेष्वपि नावकेशी केशी, केशी स भोजे सिदुरिष्टबन्धुः त्वं धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि गन्धर्वतामेष गतोऽपि रुक्षैर्नादैः समुद्वेजितः सर्वलोकः रुक्षैर्नादैः समुदे समुद्वेजित सर्वलोकः भवद्विलोकावधि गोपवाटीं भवद्विलोकावधि गोपवाटीं प्रमद्यपापः पुनरापतत् त्वां प्रमद्यपापः पुनरापत त्वां गन्धर्वतामेष गतोऽपि रुक्षैर्नादैः समुद्वेजित सर्वलोकः भवद्विलोकावधि गोपवाटीं प्रमर्ज्य पापः पुनरापत तार्क्ष्यार्पिताङ्ग्रेस्तव तार्क्ष्य एष तार्क्ष्यार्पिताङ्ग्रेस्तव तार्क्ष एष चिक्षेपवक्षो भुवि नाम चिक्षेपवक्षो भुवि नाम पादं भृगोः पदाघातकथां भृगोपदाघात <Sanye> <गाता> कथां निशम्य <Sanye> स्वेनापि <पिशेक्यं तदितीवा> <Sanye> स्वेना शक्यं तदितीव मोहात् स्वेनापि शक्यं तदितीव मोहात् तार्क्ष्यार्पिताङ्ग्रेस्तव तार्क्ष्य एष शिक्षे <Sanye> पवक्षो भुहि नामपादं भृगोः निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रपञ्चयन्नस्य खुराञ्चलं प्रपञ्चयन्नस्य खुराञ्चलं द्रागमुं चिक्षेपिथ दूरदूरं द्रागमुं च शिक्षेपित दूरदूरम् समुर्छितोऽपि ह्यतिमूर्छितेन स मूर्छितोपि ह्यतमूर्छितेन ह्यतिमूर्च्छितेन ह्यतिमूर्च्छितेन क्रोधोष्मणा खादितु माधृतस्त्वां क्रोधोष्मणा खादितु मादृतस्त्वाम् यन्नस्य खुराञ्चलं द्रागमुं च शिक्षेपिथ दूरदूरं स ह्यतिमूर्च्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतधीश्च त्वं वाहदण्डे कृततीश्च बाहादण्डं यथास्तस्य मुखे तदानीं बाहादण्डं यधास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गतासुः तद्वृद्धिरुद्ध स्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात् सप्ती भवन्नप्ययमैक्यमागात् त्वं वाहदण्डे कृतधीश्च बाघा दण्डं यथास्तस्य मुखे तदानीम् तद्वृद्धिरुद्धश्वसनो गतासुः सप्ति आलम्भमात्रेण पशोः सुराणाम् आलम्बमात्रेण पशुः प्रसादके नूत्न इवा प्रसादके नूत्न इवास्वमेधे कृते त्वया हर्षवसात् सुरेन्द्रास्त्वाम् कृते त्वया हर्षवसात् सुरेन्द्रास्त्वाम् ष्टुवुः केशव नामधेयम् तुष्टुवुः केशव नामधेयम् आलम्भमात्रेण पशुः सुराणां प्रसादके नोत्रयवा स्वमेधे कृते त्वया हर्षवसात् सुरेन्द्रास्त्वां तुष्टुवुः केशवनामधेयम् कंसायते शौरिसुतत्वमुक्त्वा कंसायते सौरिसुतत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुध्यवाच तं तद्वधोत्कं प्रतिरुध्यवाच प्राप्तेन के शिक्षपणावसाने प्राप्तेन के शिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः श्रीनारदेन त्वमभिष्टुतोऽभूः कंसायते शौरिसुतत्वमुक्त्वा तं तद्वधोत्कं प्रतिरुज्यवाच प्राप्तेन शिक्षपणावसाने क्षपणावसाने श्रीनाररेण त्वमभिष्टुतोः कदापि गोपैः सहकाननान्ते कदापि गोपैस्सहकाननान्ते निलायनक्रीडनलोलुपं त्वां निलायनक्रीडनलोलुपं त्वां मयात्मजः प्राप तमायो मयात्मज प्राप दुरन्तमायो व्योमाभिधो व्योमचरोपरोधि व्योमाभिधो व्योमचरोपरोधि कदापि गोपैः सहकाननान्ते निलायन क्रीडन लोलुपं त्वाम् मयात्मजः प्राप व्योमाभिधो व्योमाभिदो व्योमचरोपरोधि सचोरपालायित वल्लभेषु सचोरपालायित वल्लभेषु चोरायितो गोपसिषून् पशुंश्च चोरायितो गोपसिषून् पशुंश्च गुहासु कृत्वापि दधे शिलाभिः गुहासु कृत्वापि दधे शिलाभिः त्वया च बुद्ध्वा परिमर्दितोऽभूत् त्वया च बुद्ध्वा परिमर्दितोऽभूत् स चोरपालायितवल्लभेषु चोरायितो गोपशिषून् पशूंश्च गुहासु कृत्वापि दधे शिलाभिः त्वया च भूत्वा परिमर्दितोऽभूत् एवं विधैश्चाद्भुतकेलिभेदैः एवं विधैश्चाद्भुतकेलिभेदैः आनन्दमूर्चा मतुलां व्रजस्य पदे पदे नूतनयन्न सीमां पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवने सपायाः परात्मरूपिन् पवने सपायाः एवं विधैश्चाद्भुत आनन्दमूर्छामतुलां व्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवने सपायाः केसि सि अधा अनु डब्बदिकटव दशकं समाप्तम् ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಹಿರ ಓ